ദശകം മുപ്പത് സീതാദർശനം അശോകവനികയിൽ ശിംശിവ വൃക്ഷത്തിൻ്റെ താഴെ ദുഃഖിതയെങ്കിലും തേജസ്വിനിയായി കഴിയുന്ന സ്ത്രീരത്നം സീതയാണെന്ന് തിരിച്ചറിഞ്ഞെങ്കിലും ഹനുമാന് തൻ്റെ വരവ് സീതയെ അറിയിക്കുവാൻ അല്പസമയം കാത്തു നിൽക്കേണ്ടി വന്നു രാവണൻ സീതയെ വീരനായ എന്നെ വരിച്ച് രാമനെ വിടിഞ്ഞ് ജീവിതം ആസ്വദിക്കാമെന്ന് പ്രലോഭിപ്പിക്കുന്നതും കാണേണ്ടി വന്നു സീതയുടെ മനോഭാവം ഹനുമാന് മനസ്സിലാക്കുന്നതിന് ഈ രംഗം ഉപയോഗപ്പെടുന്നു र्म्ये सञ्जवने चाप्यवरोधे सीतादेवीमेष विचिन्वन्नविलोक्य कङ्गेलीनां कल्पतरूणां सौ क्लान्तो मध्ये शिंशपमास्तक्षणमात्रं तस्यामूले मूले तान्ततनुं धूम्रदुकूलं धाराळाश्रुस्नातमुखीं धूसरवेणीं एकाम् मूगां रुतिरेवं हृदि दध्यौ दिष्ट्या देवी दृष्टिपथं मे समवाप्ता नन्वेषा सा नापरयैवं भवितव्यम् एवं, एवं भावेप्येवमहोभाति कथं वा पातिं व्रत् त्यस्फादिवशाद् इत्यवधेयम् सम्यक् ज्ञातं स्वद्युतिपूरेण विदूरे गङ्गे वैशा गात्र विशुद्धिं तनुते मे जातं मन्ये जन्मफलं मे परिनम्रम् पत्नी साध्वी पत्युरियं सैव रघूणां निर्नीयैवं निर्मितनामो मनसा स स्वैरं दूरे नैरुदनारीरपि दृष्ट्वा दीपशय्या दर्शय वर्त्मेति सखोशं प्राप्तं प्रान्तं भ्रान्तमपश्यच्च दशास्यम् अग्रास्तीर्णामाशु च शय्यामधिरुह्य क्षिप्त्वा वां सुन् किङ्करकेशैः पदयोस्स सत्परिवारो दुर्गर्वान्धो दुर्वचमूचे बहुनीच मुग्धे धन्ये मैथिलकन्येऽहममुष्मिन् पीयूषेऽपि पी स्फीततरा तन्मे दद्या धर्मपरा त्वं यदि साध्वी माध्वी मोदेनाधरबिम्बीमवशाय प्रत्यग्रेण प्रेमभरेण प्रणतं माम् अत्युग्रे किं तावभरे भर्जसि भृत्यम् धर्मं चार्धं काममपि त्वं विजहासि क्षोणीसून्वै कोमलसून्वै तु नमस्ते नम्रास्या त्वं नीक्षितु मे वेच्छसि चेन्माम् अम्बां पृष्ट्वा तन्मतमङ्गीकुरुबाले दुस्सामर्थ्यात् दुर्विनया चोद्यतकृत्यं त्यक्त्वामर्त्यं देवि वृणीथादशवक्त्रम् इत्यादीनां जल्पविधीनाम् अवसाने नम्रां मूकां प्रावृतगात्रीं स तु सीतां निर्भल्स्योऽग्रं भुक्तसुखं मन्यमुखः सन् यातश्चैतज्ञेयमजानात् सह उत्कण्ठार्ता दुःखमशक्तं बहु निष्कम्बासा निष्फलमायुर्निरजयिषीद् त्वद्दूतस्तां नन्तुमियेषावतरितुं शोकान्मोहात्वास्मि तथा सङ्गमनाथा